यदा यदा हि धर्मस्य ग्लानिर्भवति भारत, अभ्युत्थानं मधर्मस्य तदात्मानं स्रजाम्यहम्। दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि, मुखं च परिशुष्यति, वेपथुश्च शरीरे मे रोमहर्षश जायते। दृष्ट्वेमं स्वजनं कृष्णा कृष्णा स्वभावः। पृच्छामि त्वां धर्मसम्मूढचेताः, यच्छेयस्यानिश्चितं ब्रूहि तन्मे शिष्यस्तोऽहं शाधि मां त्वां प्रपन्नम्। गतासून गतासूंच नानुशोचन्ति पंडिताः। यदृच्छया चोपपन्नं स्वर्गाद्वारमपावृतं, सुखिनः क्षत्रियाः पार्थ लभते युद्धमीदृशम्। हतो वा प्राप्स्यसि स्वर्गं, जित्वा वा भोक्ष्यसे महिं, तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। एवमेतद्यतात्य त्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम पुरुषो त्वमक्षरं परमं वेदितव्यं, त्वमस्य विश्वस्य परं निदानं, त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे। अनादिमध्यान्तम् अनन्तवीर्यं
अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तवन्तम्। यदाभित्यगदं तेजो जगद्वासयते अखिलं यच्चन्द्रमसि यच्चाग्नौ ततेजो विद्धि मामकम्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानं अपोहनं च वेदैश्च सर्वैः अहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम्। वेदैश्च सर्वैः अहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम्।